ॐ गणानां त्वा गणपतिं गणपतिगुं हवामहे गणपतिमिति गणापतिं हवामहे कविं उपमश्रवस्तममित्युपमश्रवः तमं ज्येष्ठराजं ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः ऊतिभिरित्यूतिभिः सादनमिति सादनं नमस्ते ते रुद्रमन्यवे मन्यव उतो ते उतो इत्युतो इषवे नम इति नमः नमस्ते ते अस्तु धन्वने बाहुभ्यामिति बाहुभ्याम् उत ते नमः नम इति नमः या ते त इषुः शिवतमा शिवतमेति शिवतमा शिवं बभूव ते धनुरिति धनुः शिवा शरव्याया या तव तया नः नो रुद्रमृडयेति मृडया या ते रुद्रशिवा तनोरघोरा अघोरा अपापकाशिनीत्यपापकाशिनी तया नः नस्तनुवा शन्तमया गिरिशन्तमयेति शन्तमया गिरिशन्तेति गिरिशन्त चाकशीहीति चाकशीः यामिषुं गिरिशन्त हस्ते गिरिशन्तेति गिरिशन्त हस्ते बिभर्ष्यस्तवे अस्तव इत्यस्तवे गिरित्रेति गिरित्रा तां कुरु मा हिगुंसीः पुरुषं जगदिति जगदो शिवेन वचसा त्वा गिरिशाच्छा वदामसीति वदामसि यथा नः सर्वमिद इज्जगदयक्ष्मम् अयक्ष्मगो सुमना असत् सुमना इति सुमनाः असदित्यसत् अवोचदधिवक्ता प्रथमः अधिवक्तेत्यधिवक्ता प्रथमो दैव्यो भिषगिति भिषगो अहिगुश्च च सर्वान् जम्भयन् सर्वाश्च च यातुधान्य इति यातुधान्यः असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गल इति सुमङ्गलः ये चेमाम् रुद्रा अभितो दिक्षो श्रिताः सहस्रशो सहस्रश इति सहस्रशः अवैषाम् एषागो हेड ईमहे इति ईमहे असौ यो अवसत्पति नीलग्रीवः अवसत्पतीत्यवसत्पति नीलग्रीवो विलोहितः नीलग्रीव इति नीलाग्रीवः विलोहित इति विलोहितः उतैनम् एनं गोपा अदृशन् इति गोपाः उदहार्य इत्युदाहार्यः उदैनम् एनं विश्वा भूतानि सह दृष्टो मृडयाति नः न इति नः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलग्रीवायेति नीलाग्रीवाय सहस्राक्षाय मेढुषे सहस्राक्षायेति सहस्राक्षाय मेढुष इति मेढुषे अथो इत्यथो ये अस्य सत्त्वानोऽहम् अहं तेभ्यो अकरं नम इति नमः प्रमुञ्च धन्वनस्त्वं त्वमुभयोः उभयोरार्त्नियोर्ज्यां
ज्यामिति ज्यां याश्च च ते हस्ते हस्तैषवः इषवः पराताः ता भगवः भगवो वप भगव इति भगवः वपेति वप अवदत्यधनुः अवदत्येत्यव तत्या धनुस्त्वं त्वगो सहस्राक्ष सहस्राक्षशते शुधे सहस्राक्षेति सहस्राक्ष शते शुध इति शता इषुधे निशीर्य शल्यानां निशीर्येति निशीर्य शल्यानां मुखा शिवः शिवो नः सुमनाः सुमना भव सुमना इति सुमनाः भवेति भव विज्यं धनुः विज्यमिति वीज्यम् धनुः कपर्दिनः कपर्दिनो विशल्यः विशल्यो बाणवान् विशल्य इति विशल्यः बाणवानु उत बाणवानिति बाणवानु उतेत्युत अनेशन्नस्य अस्येषवः इषव आभुः आभुरस्य अस्य निषङ्गथिः निषङ्गथिरिति निषङ्गथिः याते ते हेतिः हेतिर्मेढुष्टम मेढुष्टमहस्ते मेढुष्टमेति मेढुः तम हस्ते बभूव बभूव ते धनुः धनुरिति धनुः तयास्मान् अस्मान् विश्वदः विश्वदस्त्वं त्वमयक्ष्मया अयक्ष्मया परिभुज भुजेति भुज नमस्ते ते अस्तु अस्त्वायुधाय आयुधाय अनातताय अनातताय धृष्णवे अनाततायेत्यनातताय धृष्णव इति धृष्णवे उभाभ्यामुत उत ते नमः नमो बाहुभ्यां बाहुभ्यां तव बाहुभ्यामिति बाहुभ्यां तव धन्वने धन्वन इति धन्वने परिते ते धन्वनः धन्वनो हेतिः हेतिरस्मान् अस्मान् वृणक्तु विश्वदः विश्वद इति विश्वदः अथो यः अथो इत्यथो य इषुधिः इषुधिस्तव इषुधिरिति इषुधिः तवारे आरे अस्मद् अस्मन्नि निधेहि देहि तमिति तं नमो हिरण्यबाहवे हिरण्यबाहवे सेनान्ये हिरण्यबाहव इति हिरण्यबाहवे सेनान्ये दिशां सेनान्य इति सेनान्ये दिशाञ्च च पतये नमः नमो नमः नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यः पशूनां हरिकेशेभ्य इति हरिकेशेभ्यः पशूनां पतये नमः नमो नमः नमः सस्पिञ्जराय द्विषीमते पथीनां द्विषीमते पथीनां पतये नमः नमो नमः नमो बभ्रुषाय विव्याधिनेन्नानां विव्याधिन इति विव्याधिने अन्नानां पतये नमः नमो नमः नमो हरिकेशायोपवीतिने हरिकेशायेति हरिकेशाय उपवीतिने पुष्टानां उपवीतिन इत्युपवीतिने पुष्टानां पतये नमः नमो नमः नमो भवस्य हेत्यै जगतां पतये नमः नमो नमः नमो रुद्राय तदाविने क्षेत्राणां आतदाविन इत्या तथाविने क्षेत्राणां पतये नमः नमो नमः नमः सूदाय अहन्त्याय वनानां पतये नमः नमो नमः नमो रोहिताय स्थपतये वृक्षाणां पतये नमः नमो नमः नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमः नमो नमः नमो भुवन्तये वारिवस्कृताय वारिवस्कृतायेति वारिवः कृताय ओषधीनां पतये नमः नमो नमः नम उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषायेत्युच्चैः घोषाय आक्रन्दयते पत्तीनाम् इत्याक्रन्दयते पत्तीनां पतये नमः नमो नमः नमः कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते
सत्वरां पतये नमः नम इति नमः सहमानाय निव्याधिने निव्याधिना व्याधिनीनां निव्याधिन इति निव्याधिने आव्याधिनीनां पतये आव्याधिनीनामित्या आव्याधिनीनां पतये नमः नमो नमः ककुभाय निषङ्गिणे स्तेनानां निषङ्गिण इति निसङ्गिणे स्तेनानां पतये नमः नमो निषङ्गिणे इषुधिमते निषङ्गिण इति निसङ्गिणे इषुधिमते तस्कराणां इषुधिमत इति इषुधिमते तस्कराणां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां परिवञ्चत इति परिवञ्चते स्थायूनां पतये नमः नमो निचेरवे परिचराय निचेरव इति निचेरवे परिचराय अरण्यानां परिचरायेति परिचराय अरण्यानां पतये नमः नमो नमः सृगाविभ्यो जिघागोसद्भ्यः सृगाविभ्यैति सृगाविभ्यः जिघागोसद्भ्यो मुष्णतां जिघागोसद्भ्यैति जिघागोसतोभ्यः मुष्णतां पतये नमः नमो असिमद्भ्यः असिमद्भ्यो नक्तम् असिमद्भ्यैत्यसिमतोभ्यः नक्तं चरद्भ्यः प्रकृन्दानां चरद्भ्यैति चरतोभ्यः प्रकृन्दानां प्रकृन्दानामिति प्राकृन्दानां पतये नमः नमो उष्णीषिणे गिरिचराय कुलुञ्चानां गिरिचरायेति गिरिचराय कुलुञ्चानां पतये नमः नम इषुमद्भ्यो धन्वाविभ्यः इषुमद्भ्यैति इषुमतोभ्यः धन्वाविभ्यश्च धन्वाविभ्यैति धन्वाविभ्यः च वः ओ नमः नमादन्वानेभ्यः आदन्वानेभ्यः प्रतिनिधानेभ्यः आदन्वानेभ्य इत्या आतन्वानेभ्यः प्रतिनिधानेभ्यश्च प्रतिनिधानेभ्य इति प्रतिनिधानेभ्यः च वः ओ नमो नम आयच्छद्भ्यो विसृजद्भ्यः आयच्छद्भ्य इत्यायच्छतोभ्यः विसृजद्भ्यश्च विसृजद्भ्य इति विसृजतोभ्यः च वः ओ नमो नमोऽस्यद्भ्यः अस्यद्भ्यो विद्यद्भ्यः अस्यद्भ्य इत्यस्यतोभ्यः विद्यद्भ्यश्च विद्यद्भ्य इति विद्यतोभ्यः च वः ओ नमो नम आसीनेभ्यः शयानेभ्यश्च च वः ओ नमो नमः स्वपद्भ्यो जाग्रद्भ्य इति स्वपदोभ्यः जाग्रद्भ्यश्च जाग्रद्भ्य इति जाग्रतोभ्यः च वः ओ नमो नमस्तिष्ठद्भ्यो धावद्भ्य इति तिष्ठतोभ्यः धावद्भ्यश्च धावद्भ्य इति धावतोभ्यः च वः ओ नमो नमः सभाभ्यः सभापतिभ्यश्च सभापतिभ्य इति सभापतिभ्यः च वः ओ नमो अश्वेभ्यो अश्वपतिभ्यश्च अश्वपतिभ्य इत्यश्वपतिभ्यः च वः ओ नम इति नमः नमाव्याधिनीभ्यः आव्याधिनीभ्यो विविध्यन्तेभ्यः आव्याधिनीभ्य इत्या आव्याधिनीभ्यः विविध्यन्तेभ्यश्च विविध्यन्तेभ्य इति विविध्यन्तेभ्यः च वः ओ नमो नम उगणाभ्यस्त्रिगोहदेभ्यश्च च वः ओ नमो वृत्सेभ्यो वृत्सपतिभ्यश्च वृत्सपतिभ्य इति वृत्सपतिभ्यः च वः ओ नमो व्रातेभ्यो व्रातपतिभ्यश्च व्रातपतिभ्य इति व्रातपतिभ्यः च वः ओ नमो गणेभ्यो गणपतिभ्यश्च गणपतिभ्य इति गणपतिभ्यः च वः ओ नमो विरूपेभ्यो विश्वरूपेभ्यः इति विरूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्य इति विश्वरूपेभ्यः च वः ओ नमो महद्भ्यः क्षुल्लकेभ्यः महद्भ्य इति महतोभ्यः क्षुल्लकेभ्यश्च च वः ओ नमो रथिभ्यो रथेभ्य इति रथेभ्यः अरथेभ्यश्च च वः ओ नमो रथेभ्यो रथपतिभ्यश्च रथपतिभ्य इति रथपतिभ्यः
क्षत्रुभ्यः च वः वो नमः नमो नमः नमः सेनाभ्यः सेनानिभ्यः सेनानिभ्यश्च सेनानिभ्य इति सेनानीभ्यः च वः वो नमः नमो नमः नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यः क्षत्रुभ्य इति क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च सङ्ग्रहेतृभ्य इति सङ्ग्रहेतृभ्यः च वः वो नमः नमो नमः नमस्तक्षभ्यः तक्षभ्यो रथकारेभ्यः तक्षभ्य इति तक्षाभ्यः रथकारेभ्यश्च रथकारेभ्य इति रथकारेभ्यः च वः वो नमः नमो नमः नमः कुलालेभ्यः कर्मारेभ्यः कर्मारेभ्यश्च च वः वो नमः नमो नमः नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च च वः वो नमः नमो नमः नमः ईशकृद्भ्यो धन्वकृद्भ्य इति ईशकृतोभ्यः धन्वकृद्भ्यश्च धन्वकृद्भ्य इति धन्वकृतोभ्यः च वः वो नमः नमो नमः नमो मृगयुभ्यः श्वनिभ्यः मृगयुभ्य इति मृगयुभ्यः श्वनिभ्यश्च श्वनिभ्य इति श्वनिभ्यः च वः वो नमः नमो नमः नमः श्वभ्यः श्वभ्य इति श्वाभ्यः श्वपदिभ्यश्च श्वपदिभ्य इति श्वपदिभ्यः च वः वो नमः नम इति नमः ओम नमो भवाय च रुद्राय च नमः नमः शर्वाय च पशुपतये च पशुपतय इति पशुपतये च नमः नमो नीलग्रीवाय च नीलग्रीवाय च शितिकण्ठाय च शितिकण्ठाय इति शितिकण्ठाय च नमः नमः कवर्तिने च युक्तकेशाय च युक्तकेशाय दिव्युक्तकेशाय च नमः नमः सहस्राक्षाय च सहस्राक्षाय इति सहस्राक्षाय च शतधन्वने च शतधन्वन इति शतधन्वने च नमः नमो गिरिशाय च शिपिविष्टाय च शिपिविष्टाय इति शिपिविष्टाय च नमः नमो मेढुष्टमाय च मेढुष्टमाय इति मेढुतमाय चेषुमते इषुमते च इषुमत इति इषुमते च नमः नमो ह्रस्वाय च वामनाय च नमः नमो बृहते च वर्षीयसे च नमः नमो वृद्धाय च संवृद्धने च संवृद्धन इति संवृद्धने च नमः नमो अग्रियाय च प्रथमाय च नमः नम आशवे च चाचिराय अजिराय च नमः नमः शीघ्रियाय च शीभ्याय च नमः नम ऊर्म्याय च चावस्वन्याय च नमः नमः स्रोतस्याय च द्वीप्याय च चेति च नमो ज्येष्ठाय च कनिष्ठाय च नमः नमः पूर्वजाय च पूर्वजायेति पूर्वजाय चापरजाय च अपरजायेत्यपरजाय च नमः नमो मध्यमाय च चापगल्भाय च अपगल्भायेत्यपगल्भाय च नमः नमो जघन्याय च बुध्नियाय च नमः नमः सोभ्याय च प्रतिसर्याय च प्रतिसर्याय च नमः नमो याम्याय च क्षेम्याय च नमः नमः उर्वर्याय च खल्याय च नमः नमः श्लोक्याय च चावसान्याय च अवसान्यायेत्यवसान्याय च नमः नमो वन्याय च कक्ष्याय च नमः नमः श्रवाय च प्रतिश्रवाय प्रतिश्रवायेति प्रतिश्रवाय च नमः नमः आशुषेणाय च
आशुषेणायेत्याशु सेनाय चाशुरथाय आशुरथाय च आशुरथायेत्याशुरथाय च नमः शूराय शूराय चावभिन्दते अवभिन्दते च अवभिन्दत इत्यवभिन्दते च नमो वर्मिणे वर्मिणे च वरोधि सेनाय च श्रुतसेनायेति श्रुता सेनाय चेति च नमो दुन्दुभ्याय दुन्दुभ्याय चाहनन्याय आहनन्याय च आहनन्यायेत्या आहनन्याय च नमो धृष्णवे धृष्णवे च प्रमृषाय प्रमृषाय च प्रमृषायेति प्रामृषाय च नमो दूताय दूताय च प्रहिताय प्रहिताय च प्रहितायेति प्राहिताय च नमो निषङ्गिणे निषङ्गिणे च निषङ्गिण इति निसङ्गिणे चेषुधिमते इषुधिमते च इषुधिमत इति इषुधिमते च नमस्तीक्ष्णेशवे तीक्ष्णेशवे च तीक्ष्णेशव इति तीक्ष्णा इषवे चायुधिने आयुधिने च नमः स्वायुधाय स्वायुधाय च स्वायुधायेति सु आयुधाय च सुधन्वने सुधन्वने च सुधन्वन इति सुधन्वने च नमः श्रुत्याय श्रुत्याय च पथ्याय पथ्याय च नमः काट्याय काट्याय च नीप्याय नीप्याय च नमः सूत्याय सूत्याय च सरस्याय सरस्याय च नमो नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नमः कूप्याय कूप्याय चावट्याय अवट्याय च नमो वर्ष्याय वर्ष्याय चावर्ष्याय अवर्ष्याय च नमो मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च विद्युत्यायेति विद्युत्याय च नम ईध्रियाय ईध्रियाय चादप्याय आदप्याय च आदप्यायेत्या आतप्याय च नमो वात्याय वात्याय च रेष्म्याय रेष्म्याय च नमो वास्तव्याय वास्तव्याय च वास्तुपाय वास्तुपाय च वास्तुपायेति वास्तुपाय चेति च नमः सोमाय सोमाय च रुद्राय रुद्राय च नमस्ताम्राय ताम्राय चारुणाय अरुणाय च नमः नमये च नमः नम उग्राय उग्राय च भीमाय भीमाय च नमः नमो अग्रे वधाय अग्रे वधाय च अग्रे वधायेत्यग्रे वधाय च दूरे वधायेति दूरे वधाय च नमो हन्त्रे हन्त्रे च हनीयसे हनीयसे च नमो वृक्षेभ्यः वृक्षेभ्यो हरिकेशेभ्यः हरिकेशेभ्यो नमः हरिकेशेभ्य इति हरिकेशेभ्यः नमस्ताराय ताराय नमः शम्भवे शम्भवे च शम्भव इति शम्भवे च मयो भवे च मयो भव इति मयः भवे च नमः शङ्कराय शङ्कराय च शङ्करायेति शङ्कराय च मयस्कराय मयस्कराय च मयस्करायेति मयः कराय च नमः शिवाय शिवाय च शिवतराय शिवतराय च शिवतरायेति शिवातराय च नमस्तीर्थ्याय तीर्थ्याय च कूल्याय कूल्याय च नमः पार्याय पार्याय चावार्याय वार्याय च नमः प्रतरणाय प्रतरणाय च प्रतरणायेति प्रातरणाय चोत्तरणाय उत्तरणाय च उत्तरणायेत्युदोत्तरणाय च नमातार्याय आतार्याय च आतार्यायेत्या आतार्याय चालाद्याय आलाद्याय च आलाद्यायेत्या आलाद्याय च नमः षष्प्याय षष्प्याय च फेन्याय फेन्याय च नमः सिगत्याय सिगत्याय च प्रवाह्याय प्रवाह्याय च प्रवाह्यायेति प्रावाह्याय चेति च नम इरिण्याय इरिण्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्यायेति प्रापथ्याय च नमः
नमः किगोशिलाय च क्षयणाय च नमः कवर्दिने च पुलस्तये च नमः नमो गोष्ठ्याय च गोष्ठ्यायेति गोष्ठ्याय च गृह्याय च नमः नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय गह्वरेष्ठायेति गह्वरेष्ठाय च नमः नमो हृदयाय च निवेश्याय च निवेश्याय नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः नमो लोप्याय च सोलप्याय च नमः ऊर्व्याय च सौर्म्याय च नमः पर्ण्याय च वर्णशद्याय च वर्णशद्याय च नमः नमोपगुरमाणाय च अपगुरमाणायेत्यपगुरमाणाय च अभिघ्नते च अभिघ्नत इत्यभिघ्नते च नमः आख्यदते च आख्यदत इत्याख्यदते च प्रख्यदते च प्रख्यदत इति प्राख्यदते च नमः नमो वः किरिकेभ्यो देवानागो हृदयेभ्यो नमः नमो विक्षीणकेभ्यो नमः विक्षीणकेभ्य इति वीक्षीणकेभ्यः नमो हदेभ्य इत्यानिहतेभ्यः नमामीवत्केभ्यः इत्यामीवत्केभ्यः द्रापे अंधसस्पदे पदे दरिद्रन्नीललोहितेति नीलालोहिता येषां पुरुषाणां येषां पशूनां मा भेर्मा मारः अथो मो येषां मो इति मो येषां किञ्चन चना ममतु आममदित्याममतु या ते रुद्रशिवा तनोः शिवा विश्वाः भेषजीति विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नः नो मृडजीवसे जीवस इति जीवसे हिमागो रुद्राय तपसे कपर्दिने क्षयद्वीरायेति क्षयतो वीराय प्रभरामहे मतिमिति यथा नः नश्यमसद् असद्विपदे चतुष्पदे विपद इति द्विपदे चतुष्पदे विश्वं चतुष्पद इति चतुःपदे विश्वं पुष्टं ग्रामे अस्मिन्ननादुरमित्यनादुरं मृडानः नो रुद्रोत उत नः नो मयस्कृधि क्षयद्वीराय नमसा क्षयद्वीरायेति क्षयतो वीराय नमसा विधेमते त इति ते यच्छं शिञ्च चयोः योश्च च मनुरायजे आयजे पिता आयज इत्यायजे पिता ततो अश्याम तव रुद्रप्रणीता विधिप्राणीतौ मानः नो महान्तमुत उतमा मानः नो अर्भकं मानः न उक्षन्तमुत उतमा मानः न उक्षितमित्युक्षितं मानः नो वधीः पितरं मोत उत मातरं प्रिया मानः नस्तनुवः तनुवो रुद्ररीरिषः रीरिष इति रीरिषः मानः नस्तोके तनये मानः न आयुषि मानः
नो गोषु गोषु मानः नो अश्वेषु रीरिषः रीरिष इति रीरिषः वीरान् मानः नो रुद्रभामितः भामितो वधीः हविष्मन्तो नमसा विधेम ते त इति ते आरात्ते ते गोघ्ने उत इति गोघ्ने उत पूरुषघ्ने क्षयद्वीराय पूरुषघ्न इति पूरुषाघ्ने क्षयद्वीराय सुम्नं क्षयद्वीराय इति क्षयदो वीराय सुम्नमस्मे अस्मे इत्यस्मे ते अस्तु अस्मित्यस्तु रक्षा च नः नो अधि च देव ब्रूह्यधा च नः नः शर्म यच्छद्विबरुहा आह द्विबरुहा इति द्विबरुहा आह स्तुहि श्रुतं गर्तसदं युवानमिति गर्तसदं युवानं मृगन्न भीममुपहत्नुम् उग्रमित्युग्रं मृडाजरित्रे रुद्रस्तवानो अन्यन्ते ते अस्मन्नि निवबन्तु सेना इति सेना परिणः नो रुद्रस्य हेतिर्पृणक्तु परित्वेषस्य दुर्मतिरघायोः दुर्मतिरिति दुःमतिः अघायोरित्यघायोः अवस्थिरा मघवद्भ्यस्तनुष्व इति मघवतोभ्यः तनुष्व मेढ्वस्तोकाय तनयाय मृडयेति मृडय मेढुष्टमेति मेढुः तमा शिवतम शिवतमेति शिवा तमा शिवो नः सुमना भव सुमना इति सुमना भवेति भव परमे वृक्ष आयुधं निधाय कृत्तिं निधायेति निधाय कृत्तिं वसान आचर पिनाकं बिभ्रदा गहीति गहि विकिरित विकिरिदेति विलोहित नमः विलोहितेति विलोहित नमस्ते ते अस्तु भगव इति भगवः यास्ते ते सहस्रगो हेदयोऽन्यमस्मन्नि ववन्तु ता इति ताः सहस्राणि सहस्रधा बाहुवोः सहस्रधेति सहस्राधा बाहुवोस्तव हेदय इति हेदयः तासामीशानः ईशानो भगवः पराचीना भगव इति भगवः पराचीना मुखा कृधीति कृधि सहस्राणि सहस्रशः सहस्रशो ये सहस्रश इति सहस्राशः ये रुद्राधिभूम्यामिति भूम्यां तेषां सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि तन्मसीति तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाधीत्यधि नीलग्रीवाः शितिकण्ठाः नीलग्रीवा इति नीलाग्रीवाः शितिकण्ठाः शर्वाः शितिकण्ठा इति शितिकण्ठाः शर्वा अधः क्षमाचरा इति क्षमाचराः नीलग्रीवा शितिकण्ठाः नीलग्रीवा इति नीलाग्रीवाः शितिकण्ठा इति शितिकण्ठाः दिवगो रुद्रा उपश्रिता इत्युपाश्रिताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः नीलग्रीवा इति नीलाग्रीवाः विलोहिता इति विलोहिताः ये भूतानामधिपतयो विशिखासः अधिपतय इत्यधिपतयः शिखासः कवर्दिनः शिखास इति विशिखासः कवर्दिन इति कवर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु
विविध्यन्तीति विध्यन्ति पात्रेषु पिबतः पिबतो जनानिति जनान् ये पथां पथिरक्षयः पथिरक्षय ऐलमृदाः पथिरक्षय इति पथिरक्षयः ऐलमृदा यव्युधः यव्युध इति यव्युधः ये तीर्थानि प्रचरन्ति सृगावन्तः प्रचरन्तीति प्राचरन्ति सृगावन्तो निषङ्गिणः सृगावन्त इति सृगावन्तः निषङ्गिण इति निसङ्गिनः य एतावन्तश्च भूयागुंसश्च च दिशो रुद्राः रुद्राविदस्थिरे इदस्थिर इति विदस्थिरे तेषागो सहस्रयोजने वा सहस्रयोजन इति सहस्रयोजने अवधन्वानि तन्मसीति तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिषवः इषवस्तेभ्यः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दश दशोदीचीः उदीचीर्दश दशोर्ध्वाः ऊर्ध्वास्तेभ्यः तेभ्यो नमः नमस्ते ते नः नो मृडयन्तु तेयं यद्विष्मः विष्मोयः यश्च च नः नोद्वेष्टि तं वः वो जम्भे दधामि त्र्यम्बकं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनमिति पुष्टिवर्धनम् उर्वारुकमिव इव बन्धनान् मृत्योर्मुक्षीय मामृता आदो अमृतादित्यमृता आदो यो रुद्रो अग्नौ यः यो अप्सु यः अप्स्विद्यपूसु य ओषधीषु यः यो रुद्रो विश्वा भुवना विवेश आविवेश तस्मै अविवेशेत्या आविवेश तस्मै रुद्राय नमोऽस्तु अस्त्वाहुतिभागाः ओम शिंचा च मे मयः मयश्च मे प्रियं अनुगामश्च अनुगाम इत्यनुगामः च मे कामः कामश्च मे सौमनसश्च च मे भद्रं च मे श्रेयश्च च मे वस्यश्च च मे यशश्च च मे भगश्च च मे द्रविडं च मे यन्ता च मे धर्ता च मे क्षेमश्च च मे धृतिश्च च मे विश्वं च मे महश्च च मे संविदिति संविद च मे ज्ञात्रं च मे सोश्च च मे प्रसोष मृदं च मे मृदं च मे यक्ष्मं च मे नामयच्च च मे जीवातुश्च च मे दीर्घायुत्वं च दीर्घायुत्वमिति दीर्घायुत्वं च मे नमित्रम् अनमित्रं च मे भयं च मे सुगं च सुगमिति सुगं च मे शयनं च मे सूषा च सूषेति सूषा च मे सुदिनं च सुदिनमिति सुदिनं च मे इति मे इडा देवहोर्मनोः देवहोरिति देवाहोः मनुर्यज्ञनीः यज्ञनेर्बृहस्पतिः यज्ञनेरिति यज्ञानीः बृहस्पतिरुक्थामदानि शगोंसिषदो उक्थामदानीत्युक्थामदानि शगोंसिषद्विश्वे विश्वे देवाः सूक्तवाचः पृथिवी सूक्तवाच इति सूक्तावाचः पृथिवीवादः माधर्मा हिमोंसेर्मधु मनिष्ये मधु जनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यः मधुमतीं देवेभ्यो वाचं उद्यासगं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवाः अवन्तु शोभायै पितरो नो अनुमदन्तु मदन्त्विति मदन्तु। ओम शान्तिः।